वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। इतः पूर्वम् अस्माभिः माहेश्वरसूत्राणि आदिरन्तेन सहेता एवञ्च इत्संज्ञाविधायकानि सूत्राणि उपदेशे जनुनासिक इत् अलन्त्यम् न विभक्तौ तु स्माः आदिरिटुडवः शौ सत्यस्य चूटु लशक्व तद्धिते तस्य लुः इति एतानि सूत्राणि अस्माभिः आलोचितानि। इतः परं कानिचन सूत्राणि आलोचनीयानि सन्ति। वस्तुतः तेषां अ, आलोचनं एककालं सर्वम् आलोचनं समाप्य सूत्राणां यदि अध्ययनं कुर्मः तर्हि किञ्चित् स्पष्टं भवेत्। अतः अहम् एवं चिन्तयामि। तत्र किं बोद्धव्यम् इति चेत् अत्र मुख्यः विषयः वर्तते स्वरो वर्णानां विषये एतानि सूत्राणि सन्ति। ऊकालो ह्रस्वदीर्घप्लुतः उच्चैरुदात्तः नीचैरनुदात्तः समाहारः स्वरितः मुखनासिकावचनोऽनुनासिकः इति एवं रूपेण एतानि सूत्राणि सन्ति। एतेषां सूत्राणां कार्यं किम् इति चेत् एतेषां सूत्राणां कार्यं वर्णानां विषये विवरणं। किं तत्? तत्र ये वर्णाः संस्कृतभाषायां सन्ति तेषां विषये इदं भवति। अत्र अस्माकं ये वर्णाः सन्ति तत् पूर्वम् अस्माभिः आलोचिताः अपि सन्ति। तेषां किञ्चित् आनयनं कुर्मश्चेत् समस्या नास्ति। कुत्र गताः? अस्माभिः इदमत्र आलोचनं कृतमस्ति तदेव अग्रे पुनः गृह्णीमः। अत्र इदम् अवलोक्यते यत् अस्माकं समग्रा या वर्णमाला वर्तते सा एवं रूपेण वर्तते अ आ इ ई उ ऊ ऊ ऋ ऋ ऋ ल ल ए ए ऐ ऐ ओ ओ औ औ इति एवं रूपेण स्वराः क ख ग घ ङ च छ ज झ ञ ट ठ ड ढ न थ थ द ध न प फ प फ म। ततः परम् अन्तस्थः य य र ल न व म ऊष्मवर्णाः सन्ति श श स ह इति एते। वर्णोच्चारणविषये एवं किञ्चित् अवलोकनीयम् अथवा चिन्तनीयमस्ति। तद् यदि अत्र कथञ्चित् चित्रं निर्मातुं शक्यं किमपि चित्रनिर्माणे सौकर्यम् अस्ति वा? ड्रा नास्ति भवतु।
तत्र एवं हस्तेनैव किञ्चित् प्रदर्शयामि। तत्र किं चिन्तनीयमिति चेत् अस्माकं यत् मुखं वर्तते तस्य यदा अस्माभिः वर्णानाम् उच्चारणं क्रियते तदा कथं प्रयोगः कर्तव्यः इति किञ्चित् चिन्तनीयम्। यथा सामान्यतः वयं क ख इति वर्णानाम् उच्चारणं कुर्मः तदा क इति सर्वेपि वदन्ति तत्र इदं किञ्चित् अधुना चिन्तनीयम्। क इति वर्णोच्चारणकाले या अस्माकं वायुनलिका वर्तते सा वायुनलिका क्वचित् एवं पिहिता भवति। वायुनलिकायाः तत्र पिधानं भवति। एवमस्ति तर्हि एवं रूपेण सा पिहिता भवति वायुनलिका। संकोचः भवति मध्ये। यथा अस्माभिः अ, कापि नलिका गृहीता एवं च सा यदि तथा विधातुं शक्या तर्हि तथा पिधानं भवति। एवं रूपेण अत्र कण् अस्मिन् स्थाने वायुनलिकायाः तत्र पिधानं भवति उद्घाटनं भवति। एवञ्च कः क्रमः इति चेत् क इति उच्चारणम् एवं किञ्चित् एकाग्रतया यदि चिन्तनं कुर्मः का प्रक्रिया भवति सूक्ष्मतया पश्यामश्चेत् एवं वायुनलिका पूर्वं पिहिता भवति। ततः परं अधस्तात् वायुः उपरि प्रेर्यते स च वायुः तत् पिधानम् उद्घाटयति। एवं रूपेण क यदि पिधानं नोद्घाटितं भवति तर्हि वर्णोच्चारणं न भवति। एवञ्च तत्र पिधानं समग्रं भवति। सम्पूर्णतया वायुरोधः कर्तव्यः भवति। स च वायुः अभिहन्ति अभिघातं करोति। एवञ्च तदा तत्र उच्चारणं भवति। एवं रूपेण क इति वर्णोच्चारणकाले अस्माकं कण्ठे अत्र यः कण्ठमणिः इति उच्यते काक लक इत्यपि तस्य नाम वर्तते कण्ठमणिः। तस्य पृष्ठे क्वचित् वायुनलिकायाः स भागः एवं पिहितो भवति। तस्य नाम कण्ठः इति। अयं यः कण्ठमणिः वर्तते तस्य पृष्ठे क्वचिदस्ति। तद् यद्वा स्थानं भवतु तत्र व्याकरणदृष्ट्या इदं स्थानम् अपेक्षितमस्ति। अन्येषु शास्त्रेषु कण्ठः यथा आयुर्वेदे कण्ठः इति उक्ते प्रायः गलबिल गलबिलस्य आरम्भः भवति ततः आरभ्य आन्तं यावत् तत्र या जठरं यावत् सम्पूर्णा नलिका अथवा यत् किं तत् वायुशोधकं यन्त्रं शरीरे वर्तते तावत् दूरं या वायुनलिका गच्छति सा सम्पूर्णापि कण्ठरूपेण वा उच्यते तत्तत् शास्त्रीयविचारः तत्र स्यात्। अस्माकं केवलं यस्मिन् स्थाने वायुनलिकायाः पिधानं भवति तत् स्थानमेव अपेक्षितमस्ति तस्य नाम कण्ठः इति। एवञ्च तत् स्थानं यथा अस्माभिः क इति उच्चारणकाले व्यवह्रियते तद्वत् यथा प इति उच्चार्यते प तर्हि सूक्ष्मतया यदि पश्यामः तदा प इति उच्चारणकाले प इति उच्चारणकाले कण्ठस्य तथा पिधानं न भवति परन्तु ओष्ठयोः भवति। प प प क
क प इति अनयोः अव्यवहितोत्तरम् उच्चारणं कुर्मः चेत् तर्हि इदं स्पष्टं बोद्धुं शक्यते। प क क इति वर्णस्य उच्चारणकाले कण्ठस्य पिधानं भवति। प इति उच्चारणस्य समये ओष्ठयोः मेलनं भवति, तत्र पिधानं भवति। एवं रूपेण इदं ओष्ठद्वयस्य अत्र व्यवहारेण प इति वर्णस्य उच्चारणं भवति। अत्र अत्यन्तं स्पष्टम् अस्माभिः अनुभूयते। क ख ग घ इत्येतेषां वर्णानाम् उच्चारणसमये कण्ठनलिकायाः अथवा वायुनलिकायाः पिधानं कर्तव्यं भवति। प प फ ब भ इति एतेषां वर्णानाम् उच्चारणार्थम् ओष्ठयोः पिधानम् इति एव तत्र पूर्णतः पिधानं कर्तव्यम्। एवञ्च यः उपरि वायुः आयाति स च वायुः तत्र किञ्चित् रुद्धः भवति, सः अभिघातं करोति, ततः परं शब्दं जनयति। एवं रूपेण अत्र प फ इति एतेषां वर्णानाम् उच्चारणं भवति। तद्वदेव त इति वर्णः यदि उच्चार्यते, त अत्र तत् सूक्ष्मं चिन्तनं कर्तव्यं भवति। त इति वर्णोच्चारणकाले जिह्वायाः अग्रभागः दन्तानां यत् मूलमस्ति तत्र स्पृशति, संपूर्णतया स्पर्शं करोति दन्तमूले। त दन्तमूल यद्यपि इदम् उच्चारणं स्थानं दन्ताः इति कथ्यते, तथापि दन्तमूलम् इत्येव वास्तविकं स्थानमस्ति। अन्यथा यः भग्नदन्तः भवति, यस्य दन्ताः न भवन्ति, सोऽपि त इति उच्चारणं तु करोति एव। तर्हि यदि दन्ताः यदि न स्युः, दन्ताः यदि उच्चारणस्थानं, तर्हि त थ द ध न इति एवं इति वर्णानाम् उच्चारणं सः कर्तुं न शक्नुयात्। करोति च तेन इदं ज्ञायते यत् दन्तमूलमेव वास्तविकं स्थानं। तर्हि अत्र किं भवति, जिह्वा जिह्वायाः अग्रभागः मुखस्य उपरितनभागं सम्पूर्णतया दन्तमूले स्पृशति। एवं स्पर्शं कृत्वा वायुरोधं करोति। यथा क इति उच्चारणकाले प इति उच्चारणकाले वायुरोधः कृतः, तद्वदत्र त इति उच्चारणकाले अपि वायोः रोधः क्रियते। अयं यः अवरोधः एवं रूपेण अभिघातादिकं भवति। त थ द ध इति एवं वर्णानाम् उच्चारणं भवति। अस्माभिः अत्र कण्ठः, ओष्ठौ, दन्ताः इति स्थानत्रयं दृष्टं। तद्वदेव यथा अस्माभिः च इति उच्चार्यते, च इति वर्णस्य उच्चारणं कृतं तदा जिह्वायाः अग्रभागः यत्र दन्तमूलं वर्तते ततः किञ्चित् पृष्ठभागे पृष्ठतः गत्वा तत्र पुनः संपूर्णतया स्पर्शं करोति, संपूर्णतया स्पर्शं करोति। तर्हि कृत्वा एव तद् अवगन्तव्यं भवति। च च च इति संपूर्णः स्पर्शः भवति। वायुमार्गः रुद्धः भवति, वायुः आयाति, स च अभिघातं करोति। च छ ज झ इति एवं वर्णः उच्चारितः भवन्ति। इदं यत् स्थानमस्ति यत्र च इति उच्चारणकाले जिह्वायाः अग्रभागः स्पृशति, तत् स्थानं तालु इति उच्यते। तालु शब्दः उकारान्तः नपुंसकलिङ्गी भवति। तालु, तालुनी, तालूनि इति एवं रूपाणि भवन्ति। एवं तालु शब्दः। अग्रे ट इति वर्णस्य यदा उच्चारणं क्रियते अस्माभिः, ट, तर्हि तदा किं भवति, दन्तमूलं, तालुस्थानं, ततः अपि पृष्ठे अर्थात् मूर्धा, मूर्धा इत्यस्य
उपरितनभागः आङ्ग्लभाषायां टाप् इति वदन्ति खलु, शिरोभागः टाप्, मूर्धन् इति शब्दः वर्तते, मूर्धा, मूर्धानौ, मूर्धानः इति रूपाणि भवन्ति। मूर्धा इति स्थलम् इदमस्ति। तत्र जिह्वा किञ्चित् पृष्ठतः वक्रा भवति, जिह्वा किञ्चित् वक्रा भवति, तत्र उपरि भागं स्पृशति, एवञ्च तदा ट इति वर्णस्य उच्चारणं भवति। तत्रापि पुनः जिह्वायाः अग्रभागः सम्पूर्णतः वायुमार्गस्य रोधं करोति, तदा एव ट इति वर्णस्य उच्चारणं भवति। इति इदं यत् स्थानं तत् मूर्धा इति स्थानं। तस्मात् कण्ठः, तालु, मूर्धा, दन्ताः इति एवं स्थानानि अत्र दृश्यन्ते। पञ्चस्थानानि तु स्पष्टानि। कण्ठः इति एकं, तालु द्वितीयं, मूर्धा तृतीयं, दन्ताः तृतीयम्, ओष्ठौ इति चतुर्थम् इति पञ्चस्थानानि अत्र अत्यन्तं स्पष्टानि सन्ति। यद्यपि तत्र शिक्षासु अष्टौ स्थानानि वर्णानाम् उरः, कण्ठः, शिरस्तथा इति एवं रूपेण वदन्ति। उरः इत्युक्ते कण्ठात् अपि अधः क्वचित् ह, यदा ह इति उच्चार्यते तदा कण्ठस्य क इति उच्चारणकाले कण्ठस्य यः भागः पिहितः भवति, स भागः न पिहितः भवति ह इति उच्चारणकाले, ततोपि अधः तत् स्थानम् उरः इति सामान्यतः कथ्यते, उरः। एवञ्च वायुः एवं रूपेण अधस्तात् आयाति, वायुनलिकया उपरि गच्छति, एवं शिरोभागे क्वचित् आहतः सः पुनः आगत्य मुखेन निस्सरति। तस्मात् शिरः इति अपि एकं स्थानं क्वचिदुक्तमस्ति, तद्भवतु। तत् अत्र अस्माकं व्याकरणे शिरः इति स्थानं न आदृतम्। उरः इत्यपि स्थानम् आदृतं नास्ति, हकारस्य कण्ठः इत्येव स्थानम् उच्यते। तथापि शिक्षाशास्त्रे अष्टौ स्थानानि वर्णानाम् उरः, कण्ठः, शिरस्तथा इत्येवं रूपेण विवरणम् अथवा तेषां मतमस्ति। तत्र तत्र तत् शास्त्रे आनुकूल्यं वर्तते, तस्मात् तथा प्रतिपाद्यते। तर्हि अत्र पञ्चस्थानानि अत्यन्तं स्पष्टानि सन्ति। एवञ्च नासिका इत्यपि एकं स्थानम् अस्माभिः व्यवह्रियते। यदा मुखं सम्पूर्णतया पिहितं भवति, तर्हि तथापि ध्वनिस्तु आयाति, तर्हि नासिकातः ध्वनिः आयाति। यदि नासिकापिधानमपि कुर्मः तदा ध्वनिरेव कथं भवेत् इति चिन्ता जायते। तस्मात् अत्र नासिका अपि इति अपरमेकं स्थानं तत्र ग्राह्यम्। अधुना कण्ठस्थानात् निष्पन्नाः ये वर्णाः सन्ति ते कण्ठ्याः। मूर्धा इति स्थानात् निष्पन्नाः मूर्धन्याः। तालुस्थानात् निष्पन्नाः तालव्याः। दन्तस्थानात् उत्पन्नाः दन्त्याः। एवञ्च ओष्ठौ इति यत् स्थानं वर्तते ततः निष्पन्नाः ओष्ठ्याः वर्णाः इति सामान्यतः व्यवहारः वर्तते। तत्रापि अधुना इतोपि किञ्चित् सूक्ष्मं चिन्तनं कर्तव्यम्। यथा अ इति उच्चार्यते, अ इति उच्चारणकाले कंठस् अयं यः अस्माभिः कंठः इति भागः यः उक्तः सः पूर्णतः उद्घाटितः भवति। मुखे अन्यत्रापि क्वापि वायुनलिकायाः आकुञ्चनम् अथवा स्पर्शः पूर्णतः पिधानं न भवति, क्वचित् आकुञ्चनं स्यात्। अ इति वर्णः उच्चार्यते, अ। तर्हि अ इति वर्णस्य उच्चारणकाले कंठस्य व्यवहारस्तु भवति, परन्तु साक्षात् पिधानं न भवति। अत्यन्तम् उद्घाटितम् एव तिष्ठति, वायुनलिका उद्घाटिता एव तिष्ठति, पिहिता न भवति। तर्हि
अत्र इदमपि अग्रे चिन्तनीयमस्ति आ एवं रूपेण द्वयोः अपि उच्चारणसमये अथवा अवर्णस्य ये भेदाः सन्ति ये केपि आ अ इति एतेषां सर्वेषाम् उच्चारणकाले प्रायः एवमेव किञ्चित् अस्ति। ततः परम् ई ई इति वर्णः उच्चारणीयः चेत् किं कर्तव्यं भवति? च वर्णः यत्र उच्चारितः तत्र जिह्वायाः मुखस्य च आयोजनं तथा कर्तव्यं तत् स्थाने यत् तदा एव ई इति वर्णस्य उच्चारणं भवति। जिह्वायाः पार्श्वद्वयं किञ्चित् स्पृशति, मध्ये उद्घाटितमेव तिष्ठति, एवं रूपेण तत्र बिलमेव तिष्ठति, परन्तु पार्श्वद्वयं तु स्पृशति। ई यदि पार्श्वद्वयमपि स्पर्शं न कुर्यात्, मुखस्य तथा व्यवहारः एव न स्यात्, तर्हि ई इति ध्वनिः न स्यात्, अ इत्येव स्यात्। यदि समग्रं दूरं स्थापयामः तर्हि ई न भवेत्। ई इति उच्चारणार्थम् एवं रूपेण अत्र इति रूपेण अत्र किञ्चित् चिन्तनीयं यत् अत्र मुखस्य तद्बिलं पूर्णतः उद्घाटितं भवति, परन्तु किञ्चित् तु अत्र विशेषप्रयत्नः कर्तव्यः भवति। जिह्वायाः पार्श्वद्वयं तालुस्थाने स्पर्शं करोति। एवमेव अ, उ इति वर्णः अ इ उ उ इति वर्णोच्चारणकाले जिह्वायाः आवश्यकता न भवति, परन्तु द्वयोः ओष्ठयोः तथा आयोजनं कर्तव्यं भवति यत् ओष्ठयोः पूर्णतः स्पर्शः न भवति। उपरितन ओष्ठः अधस्तन ओष्ठेन पूर्णतः संलग्नो न भवति, परन्तु ओष्ठयोः एव तद् आयोजनमस्ति यस्य सहायेन ऊ इति उच्यते। तत्र वायुनिस्सरणार्थं स्थानं सर्वदैव उद्घाटितमेव तिष्ठति। पिधानं कृत्वा ततः परम् उद्घाट्यते एवं स्थितिः नास्ति। ऊ एवं तत्र यथा अस्माभिः क अथवा च प इति एतेषाम् उच्चारणानां समये किं दृष्टं यत् वायुनलिकायाः पूर्णतः पिधानं भवति, अथवा जिह्वायाः अग्रभागः सम्पूर्णं वायुमार्गस्य पिधानं करोति, अथवा द्वयोः ओष्ठयोः सम्पूर्णतः स्पर्शः भवति, ततः परम् उद्घाटनं भवति, तदा एव प इति वर्णस्य अथवा प फ ब भ इति एतेषाम् उच्चारणं भवति। परन्तु अ इ उ इति एतेषां वर्णानाम् उच्चारणकाले एवं रूपेण पूर्णतः पिधानस्य आवश्यकता न भवति इति पार्थक्यम् अस्ति। एतत् पार्थक्यं तत्र विशेषरूपेण द्रष्टव्यं भवति, अवगन्तव्यं भवति। इतोपि किञ्चित् अग्रे गच्छामः। ऋ लृ इति अ, ऋ इति यथा अस्माभिः अधुना अ, यथा कंठस्थाने कंठस्य अथवा तालुनः अथवा ओष्ठयोः पूर्णतः पिधानेन क ख ग घ क ख ग घ च छ ज झ अथवा प फ ब भ इति वर्णाः उच्चार्यन्ते, तद्वत् सम्पूर्णम् उद्घाटनं क्रियते। किञ्चित् तु प्रयत्नः कर्तव्यः एव भवति। स्वरोच्चार वर्णोच्चारणात् पूर्वं स्थितिः निर्मातव्या भवति। तत्र सामान्यतः उच्चारणकाले किं दृश्यते? अ, उच्चारणात् पूर्वम् आयोजनम्, उच्चारणानन्तरं स्थितिः इति भागद्वयं चिन्तनीयं भवति। यथा प प इति उच्चारणीयं चेत् द्वयोः ओष्ठयोः आदौ मेलनं कर्तव्यं। यदा वर्णः उच्चारितः भवति तदा ते द्वयोः ओष्ठयोः दूरीभवनम् इति पूर्वं किं भवति परं किं भवति इत्यपि अवलोकनीयं भवति। तदर्थमपि अत्र काचित् व्यवस्था व्याकरणेन चिन्त्यते। व्यवहारः अस्ति, उपयोगः अस्ति, सूक्ष्मता ज्ञातुं शक्यते। अधुना
ऋ इति वर्णः वर्तते। ऋ वर्णस्य उच्चारणं सामान्यतः यत्र मूर्धा वर्तते तत्र उच्चारणीयम् इति अस्ति। अ, एवञ्च ल इति यः वर्णः वर्तते तस्य उच्चारणं स्थानं दन्तमूलं यत्र त उच्चार्यते तत्र एव ल इति ल तु ल इति वर्णस्य, परन्तु तस्य उच्चारणकाले केचित् जनाः किं कुर्वन्ति, यतोहि तस्य ल वत् आकृतिः वर्तते, अधः ऋ वर्णवत् एकं चिह्नम् अस्ति, तस्मात् लेखनकाले एवं चिह्नम् अस्ति, तस्मात् जनाः चिन्तयन्ति लृ इति। ल र उ ल र ऋ एवं रूपेण तत्र र ध्वनिम् अपि चिन्तयन्ति, परन्तु ल वर्णे र ध्वनिः नास्ति एव। कुतः इति चेत् का युक्तिः, वस्तुतः नास्ति, युक्त्याः आवश्यकता नास्ति, तथापि ये उच्चारयन्ति प्रामादिकम् उच्चारणे उच्चारयन्ति तैः तत् समर्थनीयं भवति। तथापि यथा व्याकरणे यदा वर्णविपरिणामः भवति, क्वचित् क्वचित् यथा इकारस्य एकारः गुणः कर्तव्यः, अकारस्य आकारः कर्तव्यः, अथवा उकारस्य ओकारः भवति, तद्वत् क्वचित् क्वचित् व्याकरणे ऋकारस्य अर् इति भवति, र भवति अथवा अर् भवति इति द्वयमपि तथा तथा तत्तत् स्थाने भवति। एवञ्च ल इति वर्णस्य ल भवति अथवा अल् भवति, तत्र र इति ध्वनिः नास्ति एव। यदा ल वर्णः परिणतो भवति तदा तत्र ल अथवा अल् इति रूपेण परिणामः भवति। ऋ वर्णस्य परिणामः भवति तदा र इति भवति अथवा अर् इति भवति। तस्मात् र ध्वनेः कृते ऋ वर्णः वर्तते, ल ध्वनेः कृते ल वर्णः वर्तते, परन्तु ल इति वर्णे लृ इति उच्चारणं सर्वथा प्रामादिकम्। तत् कथञ्चित् जनाः चिन्तयन्ति, परन्तु तथा न कर्तव्यं। तस्मात् ऋ ल इत्येव साधु भवतु। ततः परम् ए इति वर्णस्य उच्चारणार्थम् ए कण्ठोऽपि व्यवहरणीयः भवति, तालु अपि व्यवहरणीयं भवति। ए ऐ तथैव स्थितिः वर्तते। ओ इत्यस्य ओ इति उच्चारणार्थं कण्ठः ओष्ठौ च, औ कण्ठः तस्मात् एतेषाम् उच्चारणस्थानं कण्ठोष्ठम् इति उक्तमस्ति। ओ ओ औ इति अनयोः कण्ठोष्ठम् उच्चारणस्थानम्, ए ऐ इति अनयोः कण्ठतालु उच्चारणस्थानम् इति उक्तमस्ति। एवञ्च अग्रे एतेषां सर्वेषाम् उच्चारणार्थं मुखं पूर्णतः उद्घाटितम् आवश्यकं भवति, तथापि ऋ इति वर्णस्य कृते अथवा लृ वर्णस्य कृते तथा सम्पूर्णम् उद्घाटनं नास्ति। कथं तर्हि एतेषां स्वरत्वेन गणना इति प्रश्नः उदेति, तस्य समाधानं तावन्नास्ति। अधुना किञ्चित् अग्रे पश्यामः। यथा अस्माभिः किं कृतं, वायुमार्गस्य पूर्णतः पिधानं कृत्वा क ख ग घ इति एवं वर्णाः उच्चारिताः, अथवा पूर्णतः उद्घाटनम् एव कृत्वा आ इ उ इति एवं स्वराः अस्माभिः दृष्टाः एवम् उच्चार्यन्ते। अधुना स इति उच्चारणं यदि कर्तव्यं तदा का स्थितिः जायते मुखे इति किञ्चित् अवलोकनीयम्। स तदा एवं वयं यदि स्वयमेव उच्चारणं कृत्वा किञ्चित् निरीक्षणं कुर्मः तदा इदं स्पष्टं भवति यत् जिह्वायाः अग्रभागः दन्तमूले अंशतः स्पृशति, अंशतः उद्घाटितः भवति। स इति एवं रूपेण अंशतः उद्घाटिता भवति, परन्तु पूर्णरूपेण स्पर्शस्य आवश्यकता नास्ति। स इति वर्णस्य उच्चारणं तदा एव सम्भवति यदि सर्वदैव वायुनिस्सरणार्थं किञ्चित् स्थानं रिक्तमस्ति, तथापि वायुः अत्यन्तम् अल्पं स्थानं यद्वर्तते ततः यदा निस्सरति तदा एव एवं घर्षणात्मकं ध्वनिं करोति, घर्षणध्वनिः भवति।
यः मूलध्वनिः वर्तते सः यद्यपि नास्ति तथापि स तर्हि द्वयोः मेलनं भवति चेत् स वर्णस्य उच्चारणं भवति। तदा घर्षणार्थं तत्र किञ्चित् बिलम् इव उद्घाटितम् आवश्यकं भवति। तद्वत् यत् दन्तमूलं वर्तते तस्य किञ्चित् पृष्ठे तालुस्थानेपि एवमेव प्रयत्नः कर्तव्यः भवति। तदा श श इति उच्चारणं भवति। एवञ्च यत् मूर्धस्थानं वर्तते तत्रैव जिह्वा एवं यथा किञ्चित् पृष्ठतः वक्रा कर्तव्या भवति तद्वत् तथा ट इति उच्चारणकाले यथा जिह्वायाः स्थितिर्भवति तद्वत् अत्र श इति वर्णस्य उच्चारणकाले स्थितिः कर्तव्या। एवञ्च तत्र जिह्वाम् आनीय किञ्चित् स्थानम् उद्घाटितं भवतु, वायोः निस्सरणं भवतु, तदा यः ध्वनिः भवति श इति एवं रूपेण मूर्धन्यः शकारः इति उच्यते तस्य उच्चारणं भवति। तत्र एतेषां त्रयाणाम् उच्चारणविषये सामान्यतः विविधाः भ्रमाः भवन्ति। कोऽपि भेदः अस्ति न वा त्रयाणां का आवश्यकता। तत्र इदं कर्तुं शक्यते यथा जिह्वायाः अग्रभागः दन्तमूले स्पर्ष्टव्यः एवञ्च पृष्ठे नेतव्यः। तदा कथं ध्वनिः भवति इति पश्यन्तु। अत्र मया यः वर्णोच्चारणे आवश्यकः ध्वनिः स न कृतः, केवलं वायुनिस्सरणस्यैव ध्वनिः कृतः। एवं रूपेण ध्वनिपरिवर्तनं भवति। तत् तत् परिवर्तनमेव अत्र तस्य भागत्रयं कृतं। तर्हि एकः भागः सकारः, एकः भागः शकारः, तृतीयः षकारः। तर्हि स श श इति एवं रूपेण त्रयः वर्णास्तु भवन्ति एव। तस्मात् एवं रूपेण दन्त्यः सकारः, तालव्यः शकारः, मूर्धन्यः षकारः इत्येवं रूपेण भेदाः अत्यन्तं स्पष्टाः सन्ति। सूक्ष्मः विचारः क्रियते। यथोक्तं यदि उच्चारणं क्रियते दन्तमूले स्पर्शः कर्तव्यः अथवा तत्र किञ्चित् रिक्तं स्थानं तालुनि किञ्चित् स्पर्शं कृत्वा किञ्चित् रिक्तं स्थापयित्वा उच्चारणं कर्तव्यं। मूर्ध्नि अपि तथैव कर्तव्यं। तदा अवश्यम् एतेषां वर्णानाम् उच्चारणं तु भवत्येव। एवं रूपेण अत्र अस्माभिः यद् दृष्टं यत् अ, अ, प इति उच्चारणस्य कृते ओष्ठयोः पूर्णतः मेलनम्, ओ अथवा उ इति उच्चारणस्य कृते ओष्ठयोः पूर्णतः उद्घाटनं। परन्तु अत्र यथा स वर्तते तत्र न पूर्णतः उद्घाटनं न पूर्णतः स्पर्शः, मध्ये एव काचित् स्थितिः वर्तते। तृतीया स्थितिः अस्ति य इति वर्णः यदा उच्चार्यते य तत्र न पूर्णम् उद्घाटनं न पूर्णः स्पर्शः न वायुघर्षणं, तथापि एकः वर्णः उच्चार्यते इत्यपि अस्ति। परन्तु यत् स्थानं वर्तते य इति उच्चारणार्थं यत् तालुस्थानं वर्तते तत्रैव जिह्वायाः पार्श्वभागं स्पर्ष्टव्यं भवति। जिह्वाभागेन स्पर्शः कर्तव्यः भवति। एवञ्च मध्ये किञ्चित् रिक्तता आवश्यकी भवति। तदा एव य इति उच्चारणं भवति। य इति उच्चारणकाले पूर्णतः वायुरोधः, वायुमार्गे रोधः न क्रियते, न पूर्णतः उद्घाटितं भवति, किञ्चित् उद्घाटितं सदैव तिष्ठति। तर्हि अयमपि चतुर्थः प्रयत्नः अस्ति इति अत्र स्थितौ वर्णोच्चारणात् पूर्वं या स्थितिः क्रियते तत्र भेदचतुष्टयम् अत्यन्तं स्पष्टम् अवलोक्यते। संपूर्णः स्पर्शः अथवा वायुमार्गपिधानं, संपूर्णम् उद्घाटनं, किञ्चित् स्पर्शः किञ्चित् उद्घाटनं, वायोः निस्सरणं घर्षणम्, एवञ्च किञ्चित् स्पर्शः किञ्चित् उद्घाटनं, वायोः घर्षणं न भवति इति एवं रूपेण वयं पश्यामः। तत्र अधुना एकैकं स्थानं गृहीत्वा तत्र एवं चतुर्भिः प्रकारैः कति वर्णाः सम्भवन्ति इति अधुना चिन्तनं कर्तव्यं। यथा क ख किञ्चित् अधिकः वायुः तत्र प्रेर्यते तर्हि
क इत्यत्र प्राणः अथवा वायुः अल्पः भवति, तस्मात् अयम् अल्पप्राणः। ख इत्यत्र अधिकः वायुः, तस्मात् महाप्राणः। ग तत्स्थाने एव ग इत्येव वर्ण इत्यपि वर्णः अस्ति। घ पुनः अल्पप्राणः महाप्राणः। एवञ्च ङ तत्रैव केवलं कण्ठे ककारस्य समये यथा कण्ठस्य पिधानं भवति तथैव पिधानं कर्तव्यम्। एवञ्च नासिकया अयं वर्णः उच्चारणीयः तदा अत्र इदं अन्य बहुषु भाषासु अ, अस्य उच्चारणं भिन्नं भिन्नं भवति, परन्तु तत्र तथा आवश्यकता नास्ति। कण्ठस्यैव पिधानं कर्तव्यं, नासिकायाः व्यवहारः कर्तव्यः। यथा न इति वदन्ति तदा न इति उच्चारणकाले दन्तमूले जिह्वास्पर्शः भवति। एवञ्च त इति उच्चारणकाले यथा स्पर्शः तथैव स्पर्शः न इति उच्चारणकाले। एवञ्च नासिकायाः अपि व्यवहारः क्रियते तदा न इति यथा भवति तद्वत् कण्ठस्य पिधानं कर्तव्यम्। एवञ्च नासिकायाः व्यवहारः कर्तव्यः तदा ङ ङ क ख ग घ ङ इति ध्वनिर्भवति। इत्येवं पञ्चवर्णाः उच्चार्यन्ते। ततः अ इति वर्णः आयाति, आ इति आयाति। एवं रूपेण वस्तुतः सर्वेभ्यः स्थानेभ्यः के वर्णाः उच्चार्यन्ते, के न उच्चार्यन्ते, कुत्र के सम्भवाः के असम्भवाः इति विषये पुनः किञ्चित् आलोचना कर्तव्या वर्तते। एतावता अस्माभिः वर्णानां चत्वारि पञ्चस्थानानि सामान्यतः सन्ति, परन्तु अत्र चत्वारि उक्तानि प्राधान्येन।